सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। पूर्वतनकक्ष्यायाम् अस्माभिः अधिकारिणः स्वरूपं कीदृशं भवेत्, अधिकारिणा किं किं कर्तव्यम् इति विचाराः दृष्टाः आसन्। अद्य अधिकारिणं प्रति सहायकभूतानि कानि, येषां प्राप्तेः अनन्तरम् अनेन ब्रह्मजिज्ञासा कर्तव्या इति विचारः अद्य निरूप्यते। वयं वेदान्तशास्त्रे आकरभूतस्य ग्रन्थस्य अस्माभिः सूत्रप्रस्थानम् इति यदुच्यते ब्रह्मसूत्रं, तस्य ग्रन्थस्य प्रथमं सूत्रं यदि अवलोकयामः, अथातो ब्रह्मजिज्ञासा इति तत्र प्रथमं सूत्रम्। तत्र अथ, अतः, ब्रह्मजिज्ञासा इति त्रिपदात्मकं सूत्रम्। तस्मिन् सूत्रे अतः अनन्तरं ब्रह्मजिज्ञासा कर्तव्या इत्यंशः सूत्रात् अवगम्यते। अतः इत्यनेन यतः लौकिकस्य वस्तुनः अनित्यत्वं, लौकिकस्य फलस्य अनित्यत्वं, न केवलं लौकिकस्य आमुष्मिकस्यापि फलस्य अनित्यत्वं सिद्धं वर्तते। अतः एव ब्रह्मजिज्ञासा कर्तव्या इति सूत्रेण निरूपणं क्रियते। तत्र मध्ये अन्यदपि पदमस्ति अथ इति। अथ इति शब्दस्य अनन्तरम् इत्यर्थम् आचार्याः, भगवत्पादशङ्कराचार्याः स्वकीये भाष्ये निरूपयन्ति। सामान्यतः एव अनन्तरम् इति शब्दं यदि वयं शृण्मः तर्हि पूर्वं किञ्चिदस्ति, अनन्तरं किञ्चिदस्ति इति वस्तुद्वयमवगम्यते। अनन्तरं ब्रह्मजिज्ञासा कर्तव्या इति तु स्पष्टमेव, किन्तु पूर्वं किमस्ति इत्येव प्रश्नो भवति। अतः तत्रापि आचार्याः भाष्ये इमं विचारं निरूपयन्ति। एकं क्षणम्। तत्र अधिकारिणं प्रति ब्रह्मजिज्ञासायां सहायकभूतानि चत्वारि साधनानि भवन्ति इति निरूपयन्ति। तमेव अंशमादाय अत्र अस्माभिः विवेकचूडामणिग्रन्थे इतः परं ये श्लोकाः पठ्यन्ते तत्र प्रथमे श्लोके अयं विचारः शङ्करभगवत्पादैः निरूपितः वर्तते। तं श्लोकं तच्छ्लोकात् आरभ्य तं विचारम् अद्यारभ्य पठामः। साधनचतुष्टयम् इत्येव लघु हेडिङ्ग् भवितुमर्हति। एतस्मिन् विचारे इतः पराः सर्वेपि श्लोकाः भवन्ति। प्रथमः श्लोकः अस्ति। अद्य विमला सुब्रह्मण्यं महाभाग अनुवादं करोति वा? करोमि महोदय। एवम्। आम्। साधनान्यत्र चत्वारि, साधनान्यत्र चत्वारि कथितानि मनीषिभिः, कथितानि मनीषिभिः, येषु सत्स्वेव सन्निष्ठा, कथितानि मनीषिभिः, अग्रिमः पादः, येषु सत्स्वेव सन्निष्ठा, येषु सत्स्वेव सन्निष्ठा, यदभावे न सिद्ध्यति,
येषु सत्स्वेव सन्निष्ठा यदभावेन सिद्ध्यति। यदभावेन उत्तमम्। मया पुनः यदभावेन सिद्ध्यति। अस्तु। पुनः मया एकदा श्लोकः पठ्यते। साधनान्यत्र चत्वारि कथितानि मनीषिभिः येषु सत्स्वेव यन्निष्ठा येषु सत्स्वेव सन्निष्ठा यदभावेन सिद्ध्यति इति अयम् 18 श्लोकः। अस्य योजनां यदि वयं कुर्मः तर्हि एवं पदानां योजना कर्तव्या। अत्र मनीषिभिः 4 साधनानि कथितानि येषु सत्सु एव सन्निष्ठा सिद्ध्यति यदभावे न सिद्ध्यति। अत्र सिद्ध्यति इति पदस्य द्विवारं अनुवादः कर्तव्यः। तदानीम् एतादृशः अर्थः अथवा अयम् अन्वयः अस्माभिः लब्धुं शक्यते। अवलोकयामः। अत्र इत्यनेन पूर्वतन विचारं संगतीकृत्य अयं श्लोकः रचितः इति स्पष्टमेव भवति। पूर्वतनं योजयित्वा यदि अत्रतन संगतिं निरूपयामः तर्हि एतादृशविचारजननी या इच्छा ब्रह्मजिज्ञासा वर्तते तत्र योग्यता विवेकादिसाधनयुतस्य एव अन्यस्य न इत्येवकारबोधित अर्थः इत्येवकारबोधितम् अर्थम् अन्वयेन व्यतिरेकेण च स्पष्टयति इति अयं श्लोकः अत्र उपस्थापनीयः। इदानीं यदा वयं कार्यकारणभावं निरूपयामः तदानीम् अन्वयः व्यतिरेकः इति अंशद्वयं प्रदर्शयामः। अन्वयः नाम तत्सत्त्वे तत्सत्त्वं, व्यतिरेको नाम तदभावे तदभावः। उदाहरणार्थम् एकं न्यायस्थलं स्वीकरोमि। न्यायदर्शने यदा अनुमानप्रमाणं निरूपयन्ति तदानीं सामान्यतः उपस्थाप्यमानः दृष्टान्तः पर्वतबन्धिदृष्टान्तः। पर्वते मया धूमः दृश्यते इति चिन्त्यताम्। तर्हि अहं यदा पर्वते धूमं पश्यामि तदनन्तरम् अनुमानं कर्तुं शक्नोमि यत् पर्वतः वह्निमान् अपि, पर्वते वह्निः अपि वर्तते। वह्निर्नाम अग्निः। कथं कर्तुं शक्यते इति चेत् अहं तयोः परस्परं साहचर्यं, यत्र यत्र धूमः अस्ति तत्र तत्र अग्निः भवेदेव। धूमः वर्तते इत्यस्य अयमेव अर्थः। धूम कारणभूत वह्निरपि तत्र वर्तते इति विचारम् अहं पूर्वं प्रत्यक्षतया दृष्टवान् अस्मि इत्यर्थः। तदेव व्याप्तिग्रहणस्थानम् इति वदामः। उदाहरणार्थं तदपि पाकशाला महानसः इत्युच्यते। पाकशालायाम् अहं वह्निं धूमं द्वयमपि एकत्र एव पश्यामि। अनन्तरम् अङ्गणमागच्छामि। अङ्गणे अपि वह्निं धूमं द्वयमपि एकत्र एव पश्यामि। इतोपि अन्यत् स्थानं गच्छामि, तत्रापि मया पुनः धूमः अग्निः इति द्वयोः अपि एकत्र भवनम्, एकस्मिन्नेव स्थाने यत्र यत्र धूमः अस्ति तत्र तत्र वह्निः अस्त्येव इति अहं तयोः साहचर्यं नाम सहभवनम्। धूमः अस्ति चेत् तेन सह एव वह्निः भवति। यथा रामः यत्र यत्र गच्छति तत्र लक्ष्मणः अपि गच्छति।
तद्वत् यत्र यत्र धूमः तत्र तत्र वह्निः इति अनयोः मिलित्वा एकत्र भवनम् इत्येषः अंशः मया गृहीतः। अयमेव अन्वयः इत्युच्यते। तत्सत्त्वे तत्सत्त्वम्। तदिति पदेन आदौ धूमं स्वीकुर्मः। पाकशालायां धूमः अस्ति, तत्सत्त्वे तत्सत्त्वं वह्निरपि अस्ति। अनन्तरम् अङ्गणे दृष्टवान्, अङ्गणे अपि धूमः वर्तते, तेन समं वह्निरपि वर्तते। पुनः अन्यत् स्थानं गतवान्, तत्रापि धूमः प्रत्यक्षेण दृश्यमानः, तदधिकरणे वह्निः अग्निः अपि मया दृष्टः। इत्थं बहुषु स्थानेषु यत्र यत्र धूमः अस्ति तत्र तत्र अग्निः मया दृष्टः इति कृत्वा तत्सत्त्वे तत्सत्त्वम् इति अन्वयः मया गृह्यते। एवमेव नदीं पश्यामि अथवा समुद्रं पश्यामि, तत्र धूमः नास्ति, समुद्रे धूमः नास्ति, एवमेव वह्निरपि नास्ति। समुद्रे अथवा जले वह्निः नास्ति, वह्निरपि नास्ति, तेन समं धूमोऽपि नास्ति। अतः तदभावे तदभावः। वह्निः यत्र नास्ति तत्र धूमोऽपि नास्ति। नद्यां दृष्टवान्, तत्र वह्निः नास्ति, धूमोऽपि नास्ति। अनन्तरं समुद्रे अवलोकनं कृतवान्, तत्रापि वह्निः नास्ति, तेन समं धूमोऽपि नास्ति। इत्थं तदभावे तदभावः इति व्यतिरेकः स्पष्टम् अवगतमिति चिन्तयामि। तत्सत्त्वे तत्सत्त्वं, तदभावे तदभावः। यत्र यत्र हेतुः अस्ति तत्र तत्र साध्यमपि अस्ति इति अन्वयः। यत्र साध्यं नास्ति तत्र हेतुरपि नास्ति इति व्यतिरेकः। इति अन्वयं व्यतिरेकम् इदं द्वयम् आदाय अवलोक्य पर्वतस्थानं गत्वा वयम् अनुमानं कर्तुं शक्नुमः, पर्वते वह्निः अस्ति। किमर्थं? तत्र प्रत्यक्षेण धूमस्य दर्शनात्। कथम् अत्र उपपादनं कुर्वन्ति इति चेत्, यत्र यत्र धूमः तत्र तत्र अग्निः मया महानसे पाकशालायां दृष्टः वर्तते। अतः अत्रापि धूमः दृश्यते चेत् अवश्यं धूमस्य अधिकरणभूते पर्वते अथवा यत्किञ्चित् अधिकरणं स्वीकुर्वन्तु, तत्र वह्निरपि वर्तते इति धूमं द्वारीकृत्य वह्निमत्वं साधयामः। एवं किं शास्त्रप्रक्रियायाम् अन्वयः व्यतिरेकः इति अनुमानप्रमाणसाहाय्यं करोति, साहाय्यं कुरुतः। समानरूपेण अत्रापि आत्मसाक्षात्कारात् पूर्वं ब्रह्मजिज्ञासा कर्तव्या अवश्यं। तथा च ब्रह्मजिज्ञासा कदा भवति इति चेत् एतानि चत्वारि साधनानि सन्ति चेदेव भवति। चत्वारि साधनानि उदाहरणेन समं सादृश्यं दर्शयामि। धूमः वह्निः कदा भवितुं शक्नोति? धूमः मया दृष्टः चेदेव। अतः धूमः अस्ति चेत् अवश्यं वह्निः वर्तते। अत्रापि चत्वारि साधनानि सन्ति वा? तर्हि ब्रह्मजिज्ञासा भवितुम् अर्हति। चत्वारि साधनानि न सन्ति चेत् ब्रह्मजिज्ञासा भवितुं नार्हति इति। चत्वारि साधनानि सन्ति चेत् सन्निष्ठा, सत् इति शब्दस्य ब्रह्म इत्यर्थः। आत्मा परमार्थस्वरूपं पारमार्थिकम् इति यत् तस्य एव सत् इति शास्त्रेषु व्यवहारः। यदि अभावः इति शब्दस्य परिचयः वर्तते, तर्हि प्रागभावः प्रध्वंसाभावः इति विभागद्वयम् अस्माभिः ज्ञातुं शक्यते। उदाहरणार्थं कश्चन
कुलालः घटस्य निर्माणं करोति। सः घटः जन्म प्राप्तवान् तर्हि उत्पन्नः इत्यर्थः। अनन्तरं स एव किञ्चित् दण्डं स्वीकृत्य तस्य उपरि ताडयति चेत् घटस्य ध्वंसो भवति। तथा च उत्पत्तेः प्राक् कुलालः यदा घटस्य निर्माणं कृतवान् तन्निर्माणात् प्राक् घटः न आसीत्, घटस्य भावः न आसीत्, सः प्रागभावः इत्युच्यते। प्राग् नाम पूर्वं, यत्किञ्चित् वस्तुनः उत्पत्तेः पूर्वं प्राक् विद्यमानः भावः प्रागभावः। वस्तु उत्पन्नं भवति, तदनन्तरं नश्यति। यस्य यस्य वस्तुनः जन्म उत्पत्तिः क्रियाजन्यत्वं वर्तते तस्य सर्वस्यापि वस्तुनः नाशः अस्त्येव। प्रकृते घटः कुलालेन निर्मितः, सः स्वयमेव यदि दण्डेन तदुपरि वेगेन ताडयति तर्हि घटस्य ध्वंसो भवति। ध्वंसानन्तरं घटः न भवति, घटस्य भावः न भविष्यति, सः एव अभावः प्रध्वंसाभावः इत्युच्यते। तथा च येषां वस्तूनां प्रागभावः प्रध्वंसाभावः वर्तते तत्सर्वमपि अनित्यम्। ब्रह्म च यत् परमार्थस्वरूपं तस्य उत्पत्तिरपि नास्ति नाशः अपि नास्ति, अतः तत् सत् प्रागभाव प्रध्वंसाभाव अभाववत् अथवा प्रध्वंसाभाव प्रागभाव अप्रतियोगी इति वदामः। प्रतियोगी नाम यस्य अभावः वर्तते, अप्रतियोगी नाम यस्य अभावः न वर्तते। सत् इति पदार्थः तादृशः यस्य कदापि अभावः न भवति। तादृशं ब्रह्म तस्मिन् निष्ठा निरन्तरं तन्मननरूपेण तन्मयरूपेण तच्चिन्तनं एषा कदा सिद्ध्यति, ब्रह्म ज्ञातुम् इच्छा कदा उदेति इति चेत् यदा चत्वारि साधनानि भवन्ति तदानीं भवति। तानि न सन्ति चेत् सन्निष्ठा ब्रह्मविषयिणी निष्ठा न सिद्ध्यति इति अन्वयं व्यतिरेकञ्च विचारं कृत्वा मनीषिणः, मनीषा नाम बुद्धिः, मनीषी नाम बुद्धिमान् पंडितः, मनीषिभिः मनीषिणा इति तृतीया बहुवचनम्, एकवचनं मनीषिभिः इति तृतीया बहुवचनं। पंडितैः ज्ञानिभिः विद्वद्भिः अत्र ब्रह्मजिज्ञासायां कर्तव्यायां चत्वारि साधनानि कथितानि सन्ति। तानि चत्वारि साधनानि कीदृशानि इति प्रश्नः उदेति चेत् तत्र अन्वयव्यतिरेकं स्वयं शङ्कराचार्याः अस्मिन् श्लोके दर्शयन्ति। येषु चतुर्षु साधनेषु सत्सु, येषु इति साधनानां विशेषणं, यानि चत्वारि साधनानि सन्ति तेषु सत्सु तानि सन्ति चेत् एव सन्निष्ठा ब्रह्मविषयिणी निष्ठा ब्रह्मजिज्ञासा सिद्ध्यति। यदभावे येषां चतुर्णां साधनानाम् अभावे सति सा ब्रह्मनिष्ठा न सिद्ध्यति। तानि एव चत्वारि साधनानि ब्रह्मजिज्ञासायाः पूर्वम् अवश्यं सम्पादनीयानि। तानि सम्पाद्यन्ते चेदेव ब्रह्मजिज्ञासा सुकरा भवति इति अनेन श्लोकेन विवक्षितः अंशः। पुनः योजनां पठित्वा श्लोकं पठामि। अत्र मनीषिभिः चत्वारि साधनानि कथितानि। येषु सत्सु एव सन्निष्ठा सिद्ध्यति, यदभावे न सिद्ध्यति इति योजना। साधनान्यत्र चत्वारि कथितानि मनीषिभिः, येषु सत्स्वेव सन्निष्ठा यदभावे न सिद्ध्यति इति 18
श्लोकः। एतावता निरूपिते अंशे कोऽपि प्रश्नः अस्ति वा? अस्तु तर्हि अग्रिमं श्लोकम् अवलोकयामः। अत्र इदानीं मया 19 श्लोकः योजितः। 20 श्लोकस्य प्रथमः द्वितीयश्च पादः अत्रैव योजितः। यतः त्रीणि वाक्यानि मिलित्वा एव अस्य वाक्यगुच्छस्य वाक्यसमुदायस्य तात्पर्यं वक्तुं शक्नुमः। अतः त्रीणि वाक्यानि मिलित्वा सन्ति। विमला भगिनी पाठयामि, अनुवदति वा? एकदा अनुवादं कुर्वन्तु। आदौ नित्यानित्यवस्तु आदौ नित्यानित्यवस्तु विवेकः परिगण्यते विवेकः परिगण्यते इहामुत्र फलभोग विरागस्तदनन्तरम् शमादिषट्कसम्पत्तिः मुमुक्षुत्वमिति स्फुटम्। समीचीनम्। आदौ नित्यानित्यवस्तु विवेकः परिगण्यते इहामुत्र फलभोगविरागस्तदनन्तरम् शमादिषट्कसम्पत्तिर्मुमुक्षुत्वमिति स्फुटम् इति अयं 19 श्लोकः वर्तते। अत्र एवं योजनां कुर्मः। आदौ नित्यानित्यवस्तु विवेकः परिगण्यते, तदनन्तरम् इहामुत्र फलभोगविरागः शमादिषट्कसम्पत्तिः मुमुक्षुत्वम् इति स्फुटम्। केवलम् अत्र नाम्ना निर्देशः कृतः। पूर्वतने श्लोके ब्रह्मजिज्ञासायाः उत्पत्तेः पूर्वं 4 साधनानि अपेक्षितानि इति निरूप्य कानि तानि इति केवलं नाम्ना निर्देशः क्रियते। प्रथमं तावत् नित्यानित्यवस्तुविवेकः, तदनन्तरम् इहामुत्र फलभोगविरागः, तदनन्तरं शमादिषट्कसम्पत्तिः इति तृतीयम्, अन्तिमं चतुर्थं मुमुक्षुत्वम्। एतानि 4 साधनानि ब्रह्मजिज्ञासायाः उत्पत्तेः पूर्वम् अपेक्षितानि। किमर्थम् एवं क्रमः अपेक्षितः इति चेत् पश्यन्तु, 4 पुरुषार्थाः सन्ति: धर्मः, अर्थः, कामः, मोक्षः। 4 अपि परमः पुरुषार्थः मोक्षः इति अस्माभिः ज्ञायते। यतः प्रथमानां त्रयाणाम्, आदौ विद्यमानानां त्रयाणां नित्यत्वं नास्ति, परमत्वं नास्ति। यतः तेषां नित्यत्वं नास्ति, अतः एव तेषां परमत्वं नास्ति। अतः चतुर्थस्य तु मोक्षस्य परमत्वमपि अस्ति, नित्यत्वमपि वर्तते। अतः स एव परमपुरुषार्थः इति, मोक्षः परमपुरुषार्थः इति ज्ञायते। तर्हि यत् समीचीनं तदेव वयं प्राप्तुमिच्छामः। तर्हि मोक्षविषयिणी यस्य वर्तते सः मुमुक्षुः। तस्मिन् विद्यमाना इच्छा मुमुक्षा इति कथ्यते। एषा मुमुक्षा आगच्छेत् नाम ततः पूर्वं ये गुणाः सन्ति, शमादयः 6 गुणाः सन्ति। अग्रे के गुणाः इति विशेषेण वदामि। शमादयः 6 गुणाः अस्माभिः
यः साधकः वर्तते तेन लभ्यन्ते चेदेव सः शमादिषट्कसम्प्राप्त्यनन्तरं मुमुक्षां प्राप्तुं शक्नोति। शमादयः गुणाः कथं सम्पादयितुं शक्यन्ते इति चेत् ततः पूर्वं वैराग्यमपेक्षितम्। इहलोके अमुत्रलोके च यत् फलं वर्तते तस्य भोगे अनुभवे वैराग्यम् आगच्छति चेत् तदनन्तरमेव शमादीनां षण्णां गुणानां संग्रहं सम्पादनं कर्तुं वयं शक्नुमः। तथा च वैराग्यं कथम् आगच्छति, वैराग्यस्य कारणं किम् इति यदि अवलोकयामः तर्हि विवेकः, नित्यानित्यवस्तुविवेकः अवगन्तव्यः। यदा एव नित्यानित्यवस्तुविवेकः अवगम्यते तदानीमेव तस्मात् अनित्यात् वस्तुनः सकाशात् वैराग्यं प्राप्तुं शक्नुमः। अतः विवेकः अस्ति चेत् वैराग्यमस्ति चेत् शमादि षण्णानां गुणानां प्राप्तौ प्रयत्नः, तत्सत्त्वे मुमुक्षा इति क्रमः आचार्यैः स्फुटं वर्तते इति निरूपितः। तत्र विवेकिनः एव वैराग्यं, विरक्तस्य एव शमादिषट्कसम्पत्तिः, शमादिसम्पन्नः एव मुमुक्षुः भवितुम् अर्हति इति क्रमः। तत्र वयं श्रुतीः द्रष्टुं शक्नुमः। बह्व्यः श्रुतयः एनं विचारं बोधयन्ति इति आदौ अत्र नाम्ना निर्देशः अलम्, एतदनन्तरम् एतेषां विस्तरेण दर्शनम् अस्ति इति अयं श्लोकः वर्तते। प्रत्येकमपि पदस्य विस्तरेण अवगमनम् अग्रिमेषु श्लोकेषु वर्तते एव, तद्वयं पश्यामः। पुनः अन्वयं पठामि। आदौ नित्यानित्यवस्तुविवेकः परिगण्यते, तदनन्तरम् इहामुत्रफलभोगविरागः, शमादिषट्कसम्पत्तिः, मुमुक्षुत्वम् इति स्फुटम् इति अत्र श्लोके अन्वयः कर्तव्यः। आदौ नित्यानित्यवस्तुविवेकः परिगण्यते, इहामुत्रफलभोगविरागस्तदनन्तरम् शमादिषट्कसम्पत्तिर्मुमुक्षुत्वमिति स्फुटम् इति 19 अयं श्लोकः। अत्र पदानि न ज्ञातानि इति जानामि, किन्तु अग्रिमेषु श्लोकेषु एतेषामेव पदानां वर्णनमस्ति इति कृत्वा तं श्लोकं प्रविशामः। अत्र निरूपितानां चतुर्णामपि पदार्थानां सम्यगर्थः अग्रिमेषु श्लोकेषु आचार्यैरेव निरूपितं वर्तते। पश्यन्तु, प्रथमं साधनम् अस्ति नित्यानित्यवस्तुविवेकः। तर्हि नित्यानित्यवस्तुविवेको नाम कः इति अनेन श्लोकेन वयं ज्ञातुं शक्नुमः। श्लोकं पाठयामि। विमला महोदय। ब्रह्म सत्यं जगन्मिथ्या, ब्रह्म सत्यं जगन्मिथ्या, इत्येवं रूपो विनिश्चयः, इत्येवं रूपो विनिश्चयः, सोऽयं नित्यानित्यवस्तु, सोऽयं नित्यानित्यवस्तु, विवेकः समुदाहृतः, विवेकः समुदाहृतः। समीचीनम्। पुनः अहमेकदा पठामि। ब्रह्म सत्यं जगन्मिथ्येत्येवं रूपो विनिश्चयः, सोऽयं नित्यानित्यवस्तु विवेकः समुदाहृतः। प्रथमः उपायः अथवा प्रथमं साधनम् इति यत् स्वीकुर्मः नित्यानित्यवस्तु विवेकः इति, तत्र एवम् अर्थः आचार्यैः निरूप्यते। ब्रह्म सत्यं, जगत् मिथ्या इति एवं रूपः
विनिश्चयः सः अयं विनिश्चयः एव नित्यानित्यवस्तुविवेकः इति समुदाहृतः। पश्यन्तु, ब्रह्म मम जीवस्य वास्तविकं स्वरूपं ब्रह्मैव। इदञ्च नित्यं, ब्रह्म नित्यं, ब्रह्म सत्यं। सत्यत्वं नाम पूर्वमपि मया निरूपितं। यस्य उत्पत्तिः नास्ति, अन्त्यश्च नास्ति, अथवा प्रध्वंसाभावः यस्य नास्ति, त्रिषु अपि कालेषु, त्रयः कालाः अस्माभिः व्यवह्रियन्ते, यद्यपि एकः एव कालः, तथापि वयम् उपाधिम् आश्रित्य भूतकालः, वर्तमानकालः, भविष्यत्कालः इति व्यवहारं कुर्मः। अतः त्रयः कालाः व्यवह्रियन्ते। त्रिषु अपि कालेषु यद्भवति तत् सत्यम् इति वक्तुं शक्नुमः। यत् त्रिषु अपि कालेषु नास्ति तत् मिथ्या इति आपाततः वदामः। पश्यन्तु, ब्रह्म अथवा आत्मा नित्यः सत्यम् इत्यंशः कथं ज्ञातुं शक्नुमः इति चेत्, तत्र श्रुतिः अस्मिन् अर्थे साहाय्यमाचरति। तां श्रुतिम् उदाहरामि, एकं क्षणम्। या यो वै भूमा तदमृतम् अतोऽन्यदार्तम्। भूमा इत्यनेन अत्यन्तं बृहद्भूतं यदस्ति, सर्वव्यापि यदस्ति ब्रह्म, तत् अमृतं, तस्य मरणधर्मः न वर्तते, तस्य नाशः नास्ति इति श्रुतेः पूर्वतनांशेन अवगम्यते। अपरः भागः यः वर्तते, अतोऽन्यदार्तम्, अतः ब्रह्मणः अन्यत् अतिरिक्तं यदस्ति तत्सर्वम् आर्तम्। आर्तं नाम मिथ्याभूतम्, अनित्यम् इत्यर्थः। इदानीम् अस्तु, ब्रह्मणि सत्यत्वं बोधयितुं श्रुतिः उपस्थिता। श्रुत्या ब्रह्मणः नित्यत्वम् अथवा सत्यत्वं स्पष्टं जातम्। यत यः मोक्षं प्राप्नोति सः पुनः न आवर्तते इत्यपि श्रुतिः बोधयति, न स पुनरावर्तते इत्यादि रूपेण। इत्येवमाभिः श्रुतिभिः ब्रह्मणः सत्यत्वं स्पष्टम्। किन्तु जगत् मिथ्या इति कथं वक्तुं शक्नुमः? यतः अयं यः लोकः, यः प्रपञ्चः, यः संसारः मया अनुभूयते, प्रत्यक्षेण, अनुमानेन, अन्येन प्रमाणेन, अयं प्रमाणेन निरूप्यमाणः चेत् प्रामाणिकः, प्रामाणिकः नाम सत्यभूतः। तर्हि कथम् इदं मिथ्या भवितुमर्हति? मिथ्या नाम सत्वरूपेण प्रतिभाति किन्तु अनित्यं, तादृशः पदार्थः मिथ्या इति वक्तुं शक्नुमः। अत्र जगदेव मिथ्या। जगत् मिथ्या इत्यंशः अस्माभिः श्रुत्या अवगम्यते। किञ्च केवलं श्रुत्या न, किम् अधिकविषयाणां तु प्रत्यक्षप्रमाणेनैव वयं मिथ्यात्वम् अवगन्तुं शक्नुमः। यत् कृतक्रियाजन्यमस्ति, यो यः पदार्थः क्रियाजन्यः वर्तते सः सर्वोऽपि पदार्थः नश्यति इति अस्माभिः दृष्टम्। अतः जगति यः प्रपञ्चः, यः पदार्थः अस्माभिः अनुभूयते, अयं पदार्थः वस्तुतः नास्ति, अस्य मिथ्यात्वमस्ति इति प्रत्यक्षतः अनुभवितुं शक्नुमः। श्रुतिः अपि इममेव अर्थं बोधयति, अतोऽन्यदार्थम् इति शब्देन। अतोऽन्यदार्थमिति श्रुत्या। इत्थं विवेकः अयमेव। ब्रह्म
नित्यं वस्तु, जगत् अनित्यं वस्तु, यत् नित्यं तदेव नित्यं, यत् अनित्यं तत् अनित्यम् इति ज्ञानं भेदेन ज्ञानमेव नित्यानित्यवस्तुविवेकः इति वक्तुं शक्नुमः। प्रकृते ब्रह्म नित्यं वस्तु, सत्यम् इत्यस्य अर्थमहं तदानीम् उक्तवान्। त्रिषु अपि कालेषु यस्य पदार्थस्य अभावः नास्ति, यस्य अभावः नास्ति सः अप्रतियोगी। प्रकृते ब्रह्म त्रिषु लोकेषु ब्रह्मणः अभावः त्रिषु अपि कालेषु नास्ति। अतः ब्रह्म त्रिषु अपि कालेषु अस्ति। त्रिषु अपि कालेषु विद्यमान अभाव अप्रतियोगी इति वक्तुं शक्नुमः। अतः त्रैकालिक निषेध अप्रतियोगित्वं सत्यत्वम् इति शास्त्रीया काचित् परिभाषा। यदि प्रश्नः पृच्छ्यते सत्यत्वम् इत्यस्य कः अर्थः अथवा नित्यत्वम् इत्यस्य कः अर्थः इति, तर्हि उत्तरम् एवं वक्तुं शक्नुमः। त्रैकालिक निषेध अप्रतियोगित्वम्। अत्र मया निषेधः इति शब्दः प्रयुक्तः। निषेधः नाम निराकरणम्। उदाहरणार्थं पुरतः किञ्चित् चित्रं पश्यामः, देवस्य चित्रं पश्यामः इति चिन्तयन्तु। तर्हि देवः तत्र वस्तुतः आगतः वा इति चेत् नास्ति इति वदन्ति। तर्हि नास्ति न इति नञ्कारेण यः प्रयोगः क्रियते सः निषेधः। ब्रह्मणि एवं कर्तुं न शक्नुमः। ब्रह्म आसीत्, अस्ति, भविष्यति। ब्रह्म न आसीत्, न अस्ति, न भविष्यति इति वक्तुं न शक्नुमः इति कृत्वा ब्रह्मणि निषेधः कर्तुं न शक्यते इत्यर्थः। अतः निषेधः अभावः, अभाव अप्रतियोगी, निषेध अप्रतियोगी। वस्तुतः शास्त्रे निषेधः इत्यनेन अत्यन्ताभावः विवक्षितः। अहं भवताम् अवगमनार्थं पूर्वं रागभावः प्रध्वंसाभावः इति अभावद्वयम् उक्तवान्। अत्यन्ताभावः नाम त्रिषु अपि कालेषु अभावः। अयम् अभावः ब्रह्मणः नास्ति। इदमेव नित्यत्वम् इत्यनेन विवच्यते। अतः सत्यत्वम् अथवा नित्यत्वम् इत्यस्य शास्त्रीया परिभाषा त्रैकालिकनिषेध अप्रतियोगित्वम् इति वक्तुं शक्नुमः। इति ज्ञानं भवेत्। एवमेव जगत्, अयं प्रपञ्चः यः मया अनुभूयमानः वर्तते, अयं नैव वर्तते। अयमपि न अयं तु न आसीत्, इदानीमपि नास्ति, अग्रेपि पश्चादपि न भविष्यति इति यज्ञानं तदेव जगन्मिथ्यात्वज्ञानम्। अयं प्रपञ्चः मिथ्या, ब्रह्म तु सत्यम् इति एवं रूपः विनिश्चयः अस्माकं सह अनुभवः भवेत्। ग्रन्थानाम् अध्ययनं यदा कुर्मः तदानीमेव भवति इति स्थितिः नास्ति। निरन्तरम् अनुभवात् अथवा निरन्तरम् अध्ययनेन अयं विचारः दृढो भवति। एवं रूपः यः निश्चयः सः एव अयं नित्यानित्यवस्तुविवेकः इति प्रथमं यत् साधनं। साधनानि चत्वारि, चतुर्षु अपि साधनेषु प्रथमं साधनम् इदमेव नित्यानित्यवस्तुविवेकः इति शब्देन विवक्षितः इति श्लोकस्य तात्पर्यम्। पुनः योजनां पठामि। ब्रह्म सत्यं, जगत् मिथ्या इत्येवं रूपः विनिश्चयः सः अयं नित्यानित्यवस्तुविवेकः इति समुदाहृतः। समुदाहृतः नाम आचार्यैः पूर्वस्मिन् श्लोके निरूपितः अथवा मनीषिभिः निरूप्यमाणः इति स्वीकर्तुं शक्नुमः। पुनरपि श्लोकं पठामि। ब्रह्म सत्यं जगन्मिथ्येत्येवं रूपोऽपि निश्चयः
सोऽयं नित्यानित्यवस्तुविवेकः समुदाहृतः इति 20 श्लोकः। एतावता प्रथमं साधनं किम् इति स्पष्टं जातम्। तर्हि यदा एतादृशः विवेकः लभ्यते अस्माभिः वैराग्यं सम्पादयितुं शक्यते इति अग्रिमं वस्तु निरूपयन्ति, अग्रिमं साधनं निरूपयन्ति। श्लोकं पाठयामि विमला भगिनी। तद्वैराग्यं जुगुप्साया तद्वैराग्यं जिगुप्साय दर्शनश्रवणादिभिः दर्शनश्रवणादिभिः देहादिब्रह्मपर्यन्ते देहादिब्रह्मपर्यन्ते अनित्यनित्ये भोगवस्तुनि। यनित्ये भोगवस्तुनि। समीचीनम्। पुनः अहमेकदा पठामि। तद्वैराग्यं जुगुप्साय दर्शनश्रवणादिभिः देहादिब्रह्मपर्यन्ते ह्यनित्ये भोगवस्तुनि इति अयं श्लोकः द्वितीयं साधनं निरूपयति। द्वितीयं साधनं किम् इति यदि अवलोकयामः, अत्र अवलोकयन्तु। इहामुत्र फलभोगविरागः द्वितीयं साधनमस्ति। इहामुत्रार्थफलभोगविरागः अत्र दृश्यमानमस्ति। इह अमुत्र फल भोग विरागः इति यदि पदानां विभजनं कुर्मः तर्हि कर्तुं शक्यते। इह इत्युक्तौ अयं लोकः, इह नाम अत्र इत्यर्थः। अत्र नाम वयं यत्र स्मः। वयं कुत्र स्मः? वयं भूलोके स्मः। अतः अयं लोकः इह लोकः इति शब्देन विवक्ष्यतः। इह इत्यनेन भूलोकः विवक्ष्यते। अनन्तरः शब्दः वर्तते अमुत्र इति। अमुत्र नाम अन्यत्र, अत्र न। येनं लोकं परित्यज्य अन्यः यः लोकः, सः स्वर्गलोकः किम् अन्यः नरकः वा यः कश्चन, अत्र तु विवक्षितः स्वर्गः, यः सर्वैः शरीरातिरिक्तः आत्मा इति यैः ज्ञायते तैः ईप्स्यमानः सामान्यः अर्थः स्वर्गः। अतः अमुत्र नाम स्वर्गलोकं स्वीकुर्मः। इह नाम भूलोकः, अमुत्र नाम स्वर्गादयः लोकाः, अन्ये लोकाः, यत्र मनुष्यदेहं परित्यज्य दिव्यं शरीरं धृत्वा सुखदुःखादीनाम् अनुभवः क्रियते, सः देशः अमुत्र। उभयत्रापि यानि फलानि सन्ति, फलं द्विविधं, सुखं वा दुःखं वा। यदि अस्माभिः पुण्यकर्माणि क्रियन्ते तर्हि सुखरूपं फलं, यदि दुष्टानि कर्माणि पापकर्माणि क्रियन्ते तर्हि दुःखं फलम्। तत्र भोगः, भोगः नाम अनुभवः इत्यर्थः। तत् इह अस्मिन् भूलोके अनेन साप्तधातुकशरीरेण वा भवितुमर्हति, अथवा अन्येषु लोकेषु स्वर्गादिषु दिव्यदेहं धृत्वापि भवितुमर्हति। उभयत्रापि वैराग्यम् आसक्तिराहित्यम्। विरागः नाम राग अभावः, रागः नाम आसक्तिः, तथा च विरागः नाम आसक्तिरहितः, आसक्तिराहित्यं, तदेव वैराग्यम् इत्युच्यते। पश्यन्तु, इह इत्यनेन अस्मिन् लोके यानि यानि अनुभव वस्तूनि सन्ति तानि विवक्षितानि। इह लोके विद्यमानानि फलानि इह फलानि, अमुत्र विद्यमानानि फलानि अमुत्र फलानि। इह लोके विद्यमानफलानि कानि इति यदि अवलोकयामः, अस्माकं सुखसाधनं यद्यदस्ति
तत् सुवर्णमाला स्यात्, समीचीनं किरीटं स्यात्, अथवा उत्तमवस्त्राणि स्युः, यद्यत् अस्माकं कृते सुखं जनयति इति चिन्तयामः, तत्सर्वं इहलोके विद्यमानं सुखं, सुखजनकं फलं, सुखरूपं फलम्। अमुत्रफलं नाम वयं यागादिकं वा कुर्मः, समीचीनकर्माणि कुर्मः, शास्त्रोक्तरीत्या एव अनुष्ठानानि कुर्मः, तर्हि तेन अपरे लोके स्वर्गादिषु लोकेषु तत्र अमरत्वं, सुरापानम् इत्थं यत्किञ्चित् पुराणेषु इत्यादिषु वर्ण्यते, तादृशं सुखम् अपरे लोके, अन्यस्मिन् लोके भवति इति अनुमानं कर्तुं शक्नुमः। अस्मिन् लोके यद्यत् फलमस्ति तत् वयं प्रत्यक्षेणैव जानीमः। यत्तु फलम् अमुत्र अन्यस्मिन् लोके वर्तते, तस्य वयम् अनुमानं कर्तुं शक्नुमः वेदभागम् आश्रित्य। तथा च प्रत्यक्षेण वा अनुमानेन वा यानि फलानि अस्माभिः गृह्यन्ते, एतेषु अस्माकम् अनुभवः एव इहामुत्र फलभोगः इत्युच्यते। एतस्मात् सकाशात् वैराग्यम् अस्माभिः प्राप्तव्यम्। इदमेव द्वितीयं साधनम् इत्यनेन विवक्षितं वर्तते। पश्यन्तु, अत्र अस्मिन् श्लोके सः विचारः निरूपितः वर्तते। योजनां पश्यामः। देहादिब्रह्मपर्यन्ते अनित्ये भोगवस्तुनि दर्शनश्रवणादिभिः या जुगुप्सा भवति तत् हि वैराग्यम् इति अस्य श्लोकस्य योजना। पश्यन्तु, देहादिब्रह्मपर्यन्तम् अनित्यम् इति प्रथमं पश्यामः। देहः नाम साप्तधातुकं शरीरं वा भवतु, सूक्ष्मशरीरं वा भवतु, यत्किञ्चित् शरीरं देहः इत्यनेन विवक्षितम्। प्रथमतया अस्माकं नित्यम् इति व्यवहारः अस्मिन् देहे भवति इति कृत्वा प्रथमम् देह इति योजितवन्तः। इदानीं प्रश्नः स्यात् अस्माकम्, अनित्यम् इति उक्त्वा अत्र ब्रह्मशब्दोपि योजितः खलु। देहम् आरभ्य ब्रह्मपर्यन्तं सर्वम् अनित्यम् इति। ब्रह्मापि अनित्यं वा इति चेत् अत्र ब्रह्म न विवक्षितं, ब्रह्मा विवक्षितः। ब्रह्म ब्रह्म अनयोः कः भेदः इति चेत्, ब्रह्म नाम निर्गुणं, नित्यशुद्धं, बुद्धं, मुक्तं तादृशं। ब्रह्मा नाम चतुर्मुख ब्रह्मा अथवा हिरण्यगर्भः, प्राणः, सूत्रात्मा इति यद्यद्वयं व्यवहारं कुर्मः सः विवक्षितः। सः सगुणं ब्रह्म इत्युच्यते। सोऽपि अनित्यः एव। निर्गुणं, शुद्धम्, अद्वितीयं ब्रह्म अतिरिच्य अन्यत् सर्वमपि अनित्यं भवति। तस्मिन् भोगवस्तुनि दर्शनश्रवणादिभिः, दर्शनम् इत्युक्तौ प्रत्यक्षं, श्रवणं नाम वेदः। वेदवाक्यं श्रुत्वा वा वयं इदम् अनित्यम् इति ज्ञातुं शक्नुमः। प्रत्यक्षेण तु अस्माभिः ज्ञायते एव। अहं किञ्चित् विविच्य वदामि। वयं यत्किञ्चित् वस्तु जायते, यत्किञ्चित् वस्तु उत्पद्यते, तत् नश्यति इति दृष्टवन्तः एव स्मः। पूर्वं यदुदाहरणं दर्शितवान् तदेव उदाहरणं दर्शयामि। घटः उत्पद्यते, अनन्तरं तस्य नाशः भवति। इत्थं दर्शनेन, प्रत्यक्षेण एव यः उत्पद्यते घटः तस्य नित्यत्वं नास्ति, तत् अनित्यं, नश्वरम् इति ज्ञातुं शक्यते। अथवा अन्यत् स्वीकुर्मः। अस्माकं सुखं जनयति पुष्पाणां माला, तां वयम् आनयामः, तत् एकस्मिन् दिने एव स्वकीयसुगन्धं परित्यजति, तस्य मौल्यमपि गच्छति। इत्थं यत्किञ्चित् वस्तु अस्माभिः लोके दृश्यते
तस्य नाशः अस्ति इति संभावना प्रत्यक्षप्रमाणेनैव ज्ञातुं शक्नुमः। अस्तु, अत्र लभ्यं तु अनित्यमेव। यागं करोमि, इष्टिं करोमि, समीचीनम् अनुष्ठानं करोमि, दानादिकं करोमि, तेन तु स्वर्गादिषु उत्तमं फलं लभ्यते। अयमपि विचारः श्रुत्या उच्यते खलु इति यदि प्रश्नं कुर्वन्ति, स्वयं श्रुतिः अपि वदति अतोऽन्यदार्थं ब्रह्म त्यक्त्वा अन्यत् सर्वं तद्यथेह कर्मचितो लोकः एवमेव अमुत्र पुण्यचितो लोकः हीयते नश्यति इति अर्थः। अर्थात् यद्यदत्र क्रियाजन्यं यत् कृतकं तत् अनित्यम् इति अस्माकम् अनुमानमस्ति इति कृत्वा पूर्वं यथा अन्वयः मया दर्शितः तद्वत् यद्यत् कृतकं, कृतकं नाम क्रियाजन्यम् इत्यर्थः, यद्यत् कृतकं तत् अनित्यम् इति अन्वयः गृहीतः अस्ति। अतः एवमेव क्रमेण अतोऽन्यदार्थमिति श्रुत्यनुग्रहादपि पुण्यचितः लोकः, अस्माभिः पुण्यं कर्म क्रियते, तेन लभ्यं स्वर्गादिकमपि अनित्यं भवति। पुण्यचितः लोकः अपि क्षीयते, हीयते, तस्यापि क्षयः वर्तते इति स्पष्टं। वयं गीतायामपि द्रष्टुं शक्नुमः। क्षीणे पुण्ये मर्त्यलोकं विशन्ति। यावत्पर्यन्तं पुण्यमस्ति तावत्पर्यन्तं तत्र अनुभवः, तदनन्तरं तु तस्य नाशः एव भवति, पुनः अयमेव लोकः आगन्तव्यः। अतः दर्शनेन श्रवणेन आदिशब्देन स्मृतिभिः अथवा अन्येन प्रमाणेन वा यद्यत् अनित्यमिति ज्ञायते तत्र अस्माकं जुगुप्सा भवति। जुगुप्सा नाम त्यक्तुमिच्छा, इदं मम कृते मास्तु इति सः भावः, तादृशी भावना एव वैराग्यम् इति उच्यते। इदानीं नित्यम् अनित्यम् इति विवेकेन कथं वैराग्यम् आगच्छति इति पश्यामः चेत् लघु दृष्टान्तं यच्छामि। अस्माकं भारते देशे पूर्वं 1000 रूप्यकाणां नोट् तत् चलति इति चिन्तयामः। अतः 1000 रूप्यकाणां पत्रं नोट् यावत्पर्यन्तं चलति स्म, तद्धनं कश्चन ददाति चेत् वयम् अवश्यं स्वीकुर्मः। मार्गे कुत्रचित् पतितं चेदपि तद् मम भवतु इति अस्माकम् आशा तत्र उदेति। किन्तु यदा आरभ्य तत् अनित्यम् इत्यनेन क्षम्यतां, यदा आरभ्य तत् न चलति, अस्मिन् देशे 1000 रूप्यकाणां व्यवहारः न चलति इति कृतं, तदनन्तरं तत्र किमपि मौल्यं नास्ति। कश्चन 1000 रूप्यकाणि ददाति चेदपि वयं तत् पत्रं न स्वीकुर्मः। किमर्थं नाम तस्य मौल्यम् अस्माभिः ज्ञायते, तत् इतः परं न चलति। एवमेव ब्रह्म केवलं सत्यं, तस्यैव मूल्यमस्ति, तदतिरिक्तस्य अनित्यस्य जगतः प्रपञ्चस्य वा मूल्यं नास्ति इति वयं जानीमः चेत् नित्यं किम् अनित्यं किम् इति भेदेन विवेकं प्राप्नुमः चेत् अनित्यवस्तुनः सकाशात् अस्माकं स्वयमेव वैराग्यम् आगच्छति। अतः नित्यानित्यवस्तुविवेकः आदौ, इहामुत्रफलभोगविरागः, अनित्यपदार्थेषु वैराग्यम् इति द्वितीयं साधनमिति आचार्यैः निरूपितम्। इति द्वितीयं साधनं। तृतीयं साधनमस्ति शमादिषट्कसम्पत्तिः। इदम् अग्रिमकक्षासु अग्रिमसप्ताहादारभ्य अवलोकयामः। शमादयः षड्गुणाः के इति अत्र नाम्ना निर्देशनं करोमि। पश्यन्तु, शमः, दमः, उपरतिः, तितिक्षा, समाधानं, श्रद्धा, इत्थं षट् गुणाः शमादिषट्कम् इत्यत्र कोष्टके अथवा एकस्मिन् सङ्ग्रहे आगच्छन्ति। एतेषां सम्पादनम् इत्येतदेव तृतीयं साधनम्। इदम् अग्रिमासु कक्षासु अवलोकयामः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्।